शास्त्रं वर्तते। त्रिपदात्मकमिदं शास्त्रम् अष्टनः इति षष्ठ्यन्तम् आ इति प्रथमान्तं विभक्तौ इति सप्तम्यन्तं पदम्। तत्र रायोहलि इत्यस्मात् शास्त्रात् हलि इति पदम् अनुवर्त्य तच्च विभक्तौ इत्यत्र विशेषणं तेन येन विधिस्तदन्तस्य इति शास्त्रं प्रपाद्य यस्मिन् विधिस्तदादावलग्रहणे इति वार्तिकेन नाम औपश्लेषिकसप्तम्यन्तम् अलबोधकं यद्विशेषणीभूतं पदं तत्र तदन्तविधिं प्रबाध्य तदादिविधि भवति इति रीत्या तदादिविधौ सति हलादौ विभक्तौ परतः अष्टनः आत्वं स्यात्। अलोन्त्यस्य इति परिभाषया च तत्र अष्टन इत्यस्य अन्त्यस्य आत्वं भवति हलादौ विभक्तौ परतः इत्यर्थः भवति। तत्र अस्मिन् सूत्रे विचारणीयः मुख्यांशः वर्तते अस्मिन् सूत्रे विभक्तौ इत्यत्र हलि विशेषणं किमर्थं तस्य किं प्रयोजनम् इति अस्माकं पूर्वपक्षः। विभक्तौ हलि विशेषणं विभक्तौ विभक्तौ वृत्तिका वर्तते अष्टनः आत्मं स्यात् हलादौ तत्र भवता जिज्ञासा कृता यद् अष्टनाविभक्तौ इत्यस्मिन् सूत्रे विभक्तौ इत्यत्र हलि विशेषणं किमर्थम् इति। तर्हि तत्र उच्यते यदि विभक्तौ हलादि इति विशेषणं न दीयते तथा सति सूत्रस्य अर्थो भविष्यति अष्टनः आत्वं स्यात् विभक्तौ परतः। तथा सति को दोषः तर्हि उच्यते अत्र किमस्ति तत्र अष्टनशब्दस्य षष्ठीविभक्तौ तत्र प्रयोगः भवति अष्टानाम् इति। तर्हि यदि अस्मिन् तर्हि अष्टानाम् इत्यत्र किमस्ति अष्टन आम् इति नान्तत्वात् षडान्ताषड् इति शास्त्रेण अष्टन इत्यस्य षट्संज्ञकात् परस्य आमः नुडागमः स्यात्। षट्चतुर्भ्यश्च इति शास्त्रेण नुट् कृते अष्टन नाम इति जाते। पुनः अष्टन नाम यदा अस्माभिः हलादौ विभक्तौ इत्युच्यते तर्हि नुट् पश्चात् आत्वं भवति अनेन शास्त्रेण अष्टानामिति सिद्ध्यति। परन्तु यथा भवता उक्तं यदि विशेषणं न दीयते तर्हि विभक्तौ परतः आत्वं स्यात्। तथा सति यदा अष्टन आम् इति अस्ति तस्मिन् काले षट्संज्ञा पश्चात् विभक्तिपरकत्वात् अष्टनः आत्वमपि प्राप्तम्। एवञ्च षट्संज्ञकात् परस्य आमः नुडागमः अपि प्राप्तः। तर्हि अनयोः शास्त्रयोः युगपत् प्राप्तिः भविष्यति। तर्हि परत्वात् नित्यत्वाच्च नित्यत्वात् कथं यतो यदा हलादि इति विशेषणं नास्ति तर्हि विभक्तिमात्रम् उक्तम् अजादि वा हलादि वा। तर्हि यदा नुट् न कृते तर्हि आम् इति विभक्तिः अस्ति परस्मिन् सति आत्वं प्राप्तं। यदि नुट् कृते तर्हि नाम इत्यपि विभक्तित्वमस्ति अतः नुट् कृतेपि तत्र आत्वं प्राप्तम्। अतः नुटे कृते अकृते च कृताकृतप्रसंगियो विधि सा नित्या। नुटि कृतेपि आत्वं प्राप्तम्। अतः नित्यत्वात् आदौ अष्टनाविभक्तौ इति शास्त्रेण आत्वं भविष्यति। आत्वे कृते सति अष्टा आम् इति जाते। अधुना अष्टा इति नान्तत्वं नास्ति अतः षट्संज्ञा नास्ति। षट्संज्ञाभावात् षट्चतुर्भ्यश्च इति शास्त्रेण आमः नुड् न स्यात्। अतः अष्टानाम् इति प्रयोगस्य सिद्धिः न स्यात् अष्टाम् इत्येव भवति। एतदर्थम् अष्टानाम् इत्यस्य सिद्धिः यथा स्यात् तदर्थं हलि इति विशेषणं देयं। तथा सति तर्हि हलादौ विभक्तौ परतः अष्टनः आत्वं तर्हि अष्टन आम् इत्यवस्थायाम् आत्वस्य प्राप्तिरेव नैव भविष्यति। अतः तेन नुट् पश्चादेव आत्वं भविष्यति। तेन अष्टानाम् इति इष्टप्रयोगस्य सिद्धिः भवति। एतदर्थं विभक्तौ हलि इति विशेषणम् आवश्यकम्। भवता उक्तं यदि विभक्तौ इत्यत्र हलि विशेषणं न दीयते तर्हि आम् इति अजादिविभक्तिपरे अपि आत्वं सिद्ध्यति। तेन अष्टामिति अनिष्टरूपः भवति अष्टानामिति न सिद्ध्यति इति भवता उक्तं। परन्तु अत्र सन्निपातविरोधः अस्ति। कुतः
अत्र सन्निपातविरोधेन सन्निपातलक्षणो विधि अनिमित्तं तद्विघातस्य इति परिभाषायाः उपस्थितिः भवति। तेन भवता यदुक्तं यद् हलादौ विभक्तौ इति विशेषणदाने अष्टानामित्यत्र आत्वं सिद्ध्यति ते भवता इति नैव वक्तुं शक्यं, यतोहि अत्र सन्निपातविरोधः अस्ति। कुतः सन्निपातविरोधः? यतोहि अत्र नान्तत्वप्रयुक्तषट्संज्ञकसन्निपातेन जायमानस्य नुटः तद्विघातकत्वे नुट् निमित्तकत्वं न सम्भवति। अतः अत्र नान्तत्वप्रयुक्तषट्संज्ञकं यदस्ति अष्टनिति तम् उपजीवीकृत्य षट्चतुर्भ्यश्च इति शास्त्रेण नुट् जातः। सः एव नुट् आत्मना हलादिविभक्तित्वं सम्पाद्य पुनः नान्तत्वप्रयुक्तः यः सन्निपातः अस्ति अष्टानां मध्ये यः सन्निपातः तस्य विघातकः नुट् नैव भविष्यति। अतः अत्र विभक्तौ हलादिविशेषणदानेपि सन्निपातपरिभाषाविरोधात् आत्वं न स्यात्। तर्हि यथा विशेषणाभावे अष्टानामित्यस्य सिद्धिः न भवति तद्वत् विशेषणदानेपि सिद्धिः न भवति। अतः पुनः हलिविशेषणं किमर्थम्? सन्निपात विधिरनिमित्तं विधि सर्ग विधिरनिमित्तं तत्र भवता अष्टानामित्यत्र भवता तत्र सन्निपातविरोधः दर्शिता। अतः सन्निपातविरोधे सति भवता अष्टानामित्यस्य हलीति विशेषणे दानेपि सिद्धि भवता नैव कर्तुं शक्यः इति भवता उक्तं। तर्हि अत्र उच्यते अत्र अस्माभिः किं क्रियते सन्निपातपरिभाषायाः अनित्यत्वम् अङ्गीक्रियते। अत्र किमस्ति अष्टनित्यस्य नान्तत्वेन षट्संज्ञा अस्ति तन्निमित्तकत्वेन षट्चतुर्भ्यश्च इति शास्त्रेण आमः नुट् भवति। अतः अत्र उपजीव्यभूतः नकारः उपजीवकं नामिति नकारः इति। अतः स एव नुट् आत्मना इदानीं हलादिविभक्तिं त्वं सम्पाद्य तेन अष्टना विभक्तौ इति शास्त्रेण आत्वे कृते हलादिविभक्तित्वं सम्पाद्य अष्टना विभक्तौ इति शास्त्रीये आत्वे कर्तव्ये तस्य निमित्तत्वं नैव भविष्यति। तर्हि अष्टन्नाम् इत्येव अष्टन्नाम् इति त्वं न अष्टन्नाम् इति। तर्हि अत्र कष्टायक्रमणे इत्यादि निर्देशात् नाम तत्र गेनिया इति सूत्रे आगतं कथं सुबिच इति दीर्घेण रामाय इत्यादिषु स्थलेषु सुबिच इति शास्त्रेण दीर्घो भवति। तर्हि तत्रैव उच्यते कष्टायकर्मणे इत्यादि निर्देशात् एषा च परिभाषा अनित्या। तर्हि इति कृत्वा अत्रापि व्यवस्थापकाय नाम तत्र सन्निपातपरिभाषया तत्र अदन्तात् नाम उपजीवकम् उपजीव्यस्य विघातकं यथा न भवति इति प्रयोजनमिति। प्रयोजनं उत्तरपक्षी वदति अत्र पूर्वपक्षत्वेन उक्तं सन्निपातपरिभाषा विरोधः आत्मं न स्यात्। उत्तरपक्षी वदति अनित्यत्वात्। सन्निपातपरिभाषायां नित्यत्वे फलं अन्यफलं होता विद्या तदागमन्यं किमस्ति तन्यदपेक्षते खलु तदागमन्यं शतानि सहस्राणि अत्र लुक् न भवति मूले आगतं शब्दात् नूनि बहुवचने श्री नूं नान्तत्वं सम्पाद्य किं प्राप्नोति दीर्घो तदेव न प्राप्नोति इदानीं न भवति सन्निपातविरोधात्। अतः अत्र सन्निपातपरिभाषायाः अनित्यत्वम् अङ्गीकृते सति अत्र अनित्यत्वं नाम इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः इत्येव।
स्थानिभावेन आगच्छति नान्तः कुत्र अष्टा इत्यत्र आत्मभविष्यति कथम् आगच्छति? अलघटितत्वमस्ति अन्तर्व्याप्तो हा, नान्तत्वं तद् षट्सङ्ख्या न प्रवर्तते, निषेधः प्रवर्तते, स्थानीयोद्भावः न प्रवर्तते। एतावता सन्निपातपरिभाषायाः अनित्यत्वम् आश्रित्य अत्र अष्टना आत्वं कृते सति अष्टानामिति सिद्धत्येव। भवता यदुक्तम् अष्टन् आविभक्तौ अस्मिन् सूत्रे हलि विशेषणं न दीयते तर्हि अष्टानामित्यस्य सिद्धिः न भवति। यदि हलादौ विभक्तौ इत्यर्थः क्रियते चेत् अष्टानामिति सिद्ध्यति इति भवता उक्तम्। परन्तु भवता यत् सन्निपातपरिभाषायाः अनित्यत्वम् अङ्गीकृतमस्ति तन्मास्तु, अपि तु आवान्तररूपेण अस्माभिः अस्य समाधानं क्रियते। कथम्? अत्र अष्टनामिति अस्ति इत्यवस्थायां षट् चतुर्भ्यश्च अनेन सूत्रेण आमः नुट् भवति। अष्टन्नाम् इति जाते नोपधायाः इति शास्त्रेण अत्र दीर्घे कृते पुनः नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपे अष्टानामिति सिद्ध्यति। अतः किम् अनेन अनित्यत्वेन इति मया जिज्ञासितम्। अनित्यत्वस्य किं फलम् इति मया जिज्ञासितम्। विरोधः नास्ति। तदेव पक्षास्ति अस्मि। तर्हि भवता यदुक्तं यद् अस्माकं मते सन्निपातपरिभाषायाः यद् मया अनित्यत्वम् अङ्गीकृतं तन्मास्तु, अपि तु तत्र अन्यथैव सिद्धिः दर्शिता। परन्तु किमस्ति इदानीं भवता या रीतिः दर्शिता तस्यामपि सन्निपातविरोधः अस्ति एव। कुतः? अत्र भवता नलोपः प्रातिपदिकान्तस्य इति शास्त्रेण अष्टान् इत्यत्र नकारस्य लोपः क्रियते। परन्तु किमस्ति तमेव नान्तत्वमाश्रित्य आमः नुट् जातः। अतः तत्र अष्टनामित्यवस्थायाम् अत्र यद् नुट् अस्ति तच्च नुट् भसंज्ञं प्रतिबध्नाति। यतो हि नुट् कृते सति इदानीम् आमिति हलादौ विभक्ति जाता, अतः तेन हलादिविभक्ति परगत्वात् भसंज्ञा इदानीम् अपगच्छति इति कृत्वा तत्र भसंज्ञायाः प्रतिबन्धकत्वं कुत्र आगतं? नुटि आगतम्। एवञ्च भसंज्ञा तत्र प्रतिबन्धकत्वेन पदसंज्ञा साधकत्वेन च नलोपः जातः। अतः परम्परया अत्रापि सन्निपातविरोधः आगच्छति। यतोहि तत्र अष्टन् इति नान्तम् उपजीवीकृत्य षट्संज्ञा जाता। षट्संज्ञा जाते सति तन्निमित्तकत्वेन षट्चतुर्भ्यश्च इति शास्त्रेण नुट् जातः। तन्निमित्तकत्वेन भसंज्ञा प्रतिबन्धकत्वेन पदसंज्ञायाः प्रवृत्तिः पदसंज्ञा जाते सति नलोपः प्रातिपदिकान्तस्य शास्त्रेण नलोपः भवति। तेन अष्टानामिति भवता साधितं। परन्तु तदेव यन्नान्तम् उपजीवीकृत्य जायमानः षट्संज्ञामाश्रित्य जायमानः नुडागमः स एव नुट् आत्मानं निमित्तीकृत्य पदसंज्ञा भसंज्ञा प्रतिबन्धकत्वेन भसंज्ञा साधकत्वेन स्वीय उपजीव्यस्य नाम नकारस्य विघातको न भविष्यति। यदि भविष्यति तर्हि सन्निपातविरोधः। अतः एतावता सन्निपातविरोधः अत्रापि आगच्छति। अतः भवता यदुक्तं यद् नलोपः प्रातिपदिकान्तस्य इति शास्त्रेण नलोपे कृते सति अष्टानामिति सिद्ध्यति तन्मास्तु, तस्यामपि सन्निपातविरोधः। पुनः सन्निपातविरोधात् भावितः यद् भवता मम मते दोषः दत्तः सः दोषः नास्ति। कुतः नास्ति? यतोहि नलोपस्य असिद्धत्वेन तद्विषये तद् अप्राप्तेः। अर्थात् नलोपः प्रातिपदिकान्तस्य इति यत् शास्त्रमस्ति सन्निपातपरिभाषा दृष्टौ सः असिद्धः। कथमसिद्धः? यतोहि कृन्मेजन्तः इत्यस्मिन् सूत्रे सन्निपातपरिभाषा भाष्ये पठिता। तदपेक्षया नलोपः प्रातिपदिकान्तस्य इति शास्त्रस्य पूर्वत्रा सिद्धिम् इति शास्त्रेण असिद्धत्वेन तद्दृष्टौ सन्निपातविरोधः नास्ति। यतोहि नलोपः प्रातिपदिकान्तस्य तद्दृष्टौ परिभाषादृष्टौ असिद्धः, अतः नकारः विद्यते एव
इति कृत्वा भवता सन्निपातपरिभाषायाः अनित्यत्वम् आश्रित्य यत् फलं दत्तं हलादौ विभक्तौ इत्यस्य तन्मास्तु अपि तु नोपधायाः इति शास्त्रेणैव दीर्घे नलोपे च कृते अष्टानामिति सिद्ध्यति। अतः भवता यत् समाधानं दत्तं सन्निपातपरिभाषायाः अनित्यत्वम् आश्रित्य यत् समाधानं दत्तं तत् न साधुः। विरोधाभावः कथं? पुनः एकवारं तस्य विरोधाभावः पूर्वतः सिद्धं खलु नलोपः प्रातिपदिकान्तस्य इति किं त्रिपादिशास्त्रम् अस्ति। नलोपः प्रातिपदिकान्तस्य इति शास्त्रं त्रिपादिशास्त्रं वर्तते। एवञ्च कृन्मेजन्तः इति सपादि कृन्मेजन्तः अस्मिन् सूत्रे सन्निपातलक्षणो विधि अनिमित्तं तद्विघातस्य अत्र कृन्मेजन्तः अनेन सह तत्र सन्निपात पूर्वापरिक्तमस्ति वा षड्भोलुकि अनेन सह अस्ति? उभयोः सह षड्भोलुकि। इदानीं कथं तत्र अस्ति पुनः वदतु एकवारं। स्थितिं वदतु, अत्र क्रियां वदतु। इदानीम् अनेन उक्तं अत्र सन्निपातपरिभाषा पुनः तदवस्था। हा। इदानीं कथं न तदवस्था? यतोहि अत्र सन्निपातपरिभाषा कुत्र ज्ञापिता कृन्मेजन्ता इत्यत्र स्थितिः का अस्ति इदानीम्? अष्टनामस्ति, अष्टनामस्ति। नूडागमः सञ्जातः। हाँ षड् न नाम उदादीर्घे तस्मिन् पक्षे उदादीर्घे अष्टान् इदानीं कथं नाम पुनः अत्र नाम अष्टान् नामिति अस्ति। अत्र किं षट्चतुर्भ्यश्च अनेन शास्त्रेण नुड्भवति तेन नाम इति रूपं भवति। एवञ्च अत्र किमस्ति अष्टन् इत्यत्र यः नकारः वर्तते तस्य न लोपः प्रातिपदिकान्तस्य अनेन शास्त्रेण लोपः प्राप्तः। अत्र न लोपः प्रातिपदिकान्तस्य इति शास्त्रं वर्तते त्रिपादिशास्त्रम्। एवञ्च या परिभाषा वर्तते सन्निपातलक्षणो विधि अनिमित्तं तत्र पठिता अतः स सपादि परिभाषा वर्तते। एवं भवति वा? तत्र यत्र पठिता तत्र सपादि भवति, तत्र ज्ञापिता। इदानीं पूर्वपरिभावः कथमस्ति? कम अपेक्षया सिद्धत्वम् अस्माभिः बोध्यते? कृन्मेजन्ता इति सूत्रम् अपेक्षया सिद्धत्वं बोध्यते वा षड्संज्ञां दृष्ट्या? तत्र तु प्रयोजनमेव नास्ति। अनेन किम् उक्तम्? अष्टानाम् इत्यत्र भवद्भिः उक्तं सन्निपातपरिभाषा विरोधः अस्ति। अस्ति कथम् अस्ति? मध्ये भसंज्ञा प्रतिबन्धकत्वेन साधकत्वेन सन्निपातविरोधात्। भवान् वदति नकारस्य असिद्धत्वात्। कम् अपेक्षया असिद्धत्वम्? अत्र यः सन्निपातलक्षणोद्यनिमित्तं तद्विघातस्य इति या परिभाषा वर्तते सिद्धत्वम् इति वक्तव्यं। षट्संज्ञा किं षट्संज्ञापेक्षया सिद्धत्वं भविष्यति। भवद्भिः वैपरीत्येन उच्यते। किम् उच्यते भवद्भिः? इदानीम् अष्टानाम अनेन उक्तं नोबधाय इति सूत्रेण त्वया उक्तं। नोबधाय इति सूत्रेण अष्टानाम इति रूपं भविष्यति। पुनः सन्निपातविरोधः आगतः, उद्भावितः। इदानीं भवान् वदति सन्निपातविरोधः नास्ति। यतो सन्निपातपरिभाषा अत्र न प्रवर्तते। कथं न प्रवर्तते? यतोहि यत्र किमस्ति नलोपकार्यस्य त्रिपादित्वात् अत्र असिद्धत्वमस्ति। नलोपस्य प्रश्नः षट्संज्ञापेक्षया। भवान् कृन्मेजन्तः किं वदति? तत्तु इदानीं यदा असिद्धत्वम् आगतं तदा तत्र किम् अस्ति? सर्वदा नकार एव अस्ति। अतः षट्संज्ञा नास्ति इति वक्तव्यमस्ति। सिद्धत्वात् नास्ति। इदानीं विरोधेव नास्ति। इदानीं भवता किं वक्तव्यमासीत् पुनः वदतु। कृन्मेजन्ता इति सूत्रपठितत्वेन वदतु अग्रे। कृन्मेजन्तः अस्मिन् सूत्रे सन्निपातपरिभाषा पठिता। एवञ्च तदपेक्षया किं षट्संज्ञापेक्षया तस्य नलोपप्रातिपदिकान्तस्य अस्य शास्त्रस्य किमस्ति? पूर्वं त्वया किं न वक्तव्यं? तन्न वक्तव्यं। त्वम् अभिप्रायः भवद्भिः यद् वक्तव्यमस्ति तद् पूर्वं किं सज्जी यत् तद् वक्तव्यं। यदा अस्माभिः ज्ञायते तदा किं भवति? यद् भवद्भिः ज्ञायते भवान् तदेव वदिष्यति। मया यदा बोध्यते तदापि भवान् तदेव वदिष्यति। भवान् वदतु।
अत्र जनता इति सूत्रपठितत्वेन इतः अग्रे भवति किं वक्तव्यं किन्मे जनता इत्यस्मिन् सूत्रे सन्निपातपरिभाषा पठिता अतः किं सन्निपातपरिभाषा या वर्तते सापि सपादिपरिभाषा वर्तते। अत्र सपादित्वात् अत्र पूर्वत्रा सिद्धमिति शास्त्रेण सन्निपातपरिभाषा दृष्ट्या न लोपः सिद्धः इति पूर्वम् उक्तम्। परन्तु चिन्ता का अस्ति जातं तर्हि किम् आगतं तर्हि अत्र सन्निपातपरिभाषा तत्र संज्ञा विभाग तो न जाता परंपरा आगतं तदेव आगतं न लोपः न जातः एतावत् सत्संज्ञा अस्ति अन्ततो नास्ति सन्निपातः एवं जाते किन्तु तत्र यथा असिद्धं बहिरङ्गमन्तरङ्गे सूत्रं ज्ञापितं यत् परिभाषा या साष्टी परिभाषा उच्यते किन्तु कृन्वे जनते सूत्रेण परिभाषा ज्ञापिता नास्ति भेदः वर्तते पठित परिभाषां अन्तर्भावः कं प्रतीक्षा पूर्वोत्तम पूर्वोत्तम संज्ञा परिभाषा दृष्ट्या अस्ति नहीं संज्ञा दृष्ट्या तत्तु अवगतं परन्तु यदि कथं तत्र ज्ञापित परिभाषानां तद् व्यवहारो भवति तर्हि पठितानां का व्यवहारः ज्ञापिता नास्ति यस्य ज्ञापनं न अग्रे निर्णयः अस्ति यस्य ज्ञापकं न ज्ञापकम् अस्ति ज्ञापकं न उक्तम् एतावत् इयं परिभाषा ज्ञापिता येन केन ज्ञापिता तद्द्रष्टव्यं न ज्ञापिता नास्ति लौकिकी परिभाषा तत्र भाष्यकारे अन्ते आगतिकारे या न्यायस्य तस्यापि ज्ञापनमस्ति कुत्रापि अस्ति परन्तु ज्ञापकं लिखितं नास्ति एवं कुत्रचित् ध्वनितः तर्हि यत्र ध्वनितः तद्देशं व्यवहारः भविष्यति परन्तु वयं जानीमः लौकिकन्यायसिद्धा अस्ति परन्तु भाष्यकारे सर्वापि परिभाषा ज्ञापकसिद्धा तर्हि कथं ज्ञापकसिद्धा तर्हि यत्र ज्ञापकं नोपन्यस्तं ज्ञापकमन्वेषणीयम् अस्ति ज्ञापकसिद्धैव नाम तत्र सन्निपातपरिभाषा दृष्टौ नलोपस्य असिद्धत्वेन नलोपस्य असिद्धत्वेन तत्र निमित्तभूतः नकारः अस्त्येव इति कृत्वा तत् सन्निपातविरोधः नास्ति इति भवता उक्तं। तर्हि अत्र उच्यते यदि भवता यद्भवता उक्तं सन्निपातदृष्टौ नलोपस्य असिद्धत्वमिति तद्भवता नैव वक्तुं शक्यं। कुतः? तत्र किमस्ति कृन्मेजन्त इति सूत्रे तत्र भगवता भाष्यकृता सन्निपातपरिभाषायाः दोषनिरूपणावसरे हे गौरी इत्युक्तं। तत्र हे गौरी इत्यत्र किमस्ति संबोधने गौरीशब्दात् सु सम्बुद्धिसंज्ञायाम् अनुबन्धलोपे गौरी स इति दीर्घैकारान्तः पुनः सम्बुद्धिसंज्ञा नाम सम्बुद्धौ परस्मिन् सति अम्बार्थनद्यो ह्रस्व इति ह्रस्वे कृते गौरी स इत्यवस्थायाम् एङ्ह्रस्वात् समुदे इति शास्त्रेण सम्बुद्धिलोपे कृते हे गौरी इति भवति। परन्तु यथा तत्र भाष्यरीत्या यदा भवता अत्र स्थले हे गौरी इत्यत्र परिभाषा यदा अङ्गीक्रियते तर्हि अस्याः परिभाषायाः अतिव्याप्तिः स्यात् अलक्ष्ये लक्षणगमनात्। यतोहि कथम् अतिव्याप्तिः? अत्र ह्रस्व नाम किं नहीं अर्थात ह्रस्व नहीं अत्र सम्बुद्धिसंज्ञकं प्रत्ययं निमित्तीकृत्य ह्रस्वः जातः स एव ह्रस्वः आत्मानं निमित्तीकृत्य सम्बुद्धिसंज्ञकस्य प्रत्ययस्य विघातके कर्तव्ये निमित्तं नैव भविष्यति। अतः सन्निपातपरिभाषायाः अत्र प्रवृत्तिः यदा भविष्यति तर्हि सन्निपात नाम अस्याः परिभाषायाः अतिव्याप्तिः स्यात्। अत्र सन्निपातपरिभाषा न इष्टा यदि प्रवर्तते तर्हि हे गौरी इति रूपं न सिद्ध्यति। नहीं अस्ति किमस्ति यथा यदि भवता उक्तं तत्र अष्टान्नाम इत्यत्र सन्निपातदृष्टौ नलोपस्य असिद्धत्वमिति तर्हि अत्र किमस्ति? यदि अत्रापि उच्यते
सन्निपातदृष्टि किमस्ति नाम अष्टन् गौरी इत्यत्र स्थानिवद्भावेन लोपपश्चात् स्थानिवद्भावेन अथवा तत्र प्रत्ययलोपे प्रत्ययलक्षणेन सम्बुद्धि सति इदानीं सकारः पुनः आगतः, अतः ह्रस्वनिमित्तः यः सन्निपातः सः विघातः नास्ति, निमित्तः अस्ति एव इति कृत्वा सन्निपातपरिभाषा न प्रवर्तते। परन्तु यदि तथा उच्यते भवता तर्हि परिभाषायाः भगवता भाष्यकृता यद् अतिव्याप्तिपरं भाष्यं तद्भाष्यम् असङ्गतम्। यतोहि तत्र भगवता भाष्यकृता परिभाषायाः अतिव्याप्तिः दर्शिता, परन्तु या रीतिः भवता उक्ता नाम अत्र परिभाषा न प्रवर्तते प्रत्ययलक्षणेन, तर्हि दोषः नास्ति, परिभाषा न प्रवर्तते, परन्तु भगवता भाष्यकृता दोषः दत्तः, अतः अतिव्याप्तिपरं भाष्यम् असङ्गच्छते। परन्तु यदि तत्र भाष्यसंगमनाय यदि भवता उच्यते यदत्र सन्निपातः यः अस्ति गौरी स अनयोर्मध्ये सः सन्निपातः अशास्त्रीयः, कुतः प्रत्ययलक्षणेन आगतत्वात् सन्निपातः अशास्त्रीयः, नाम अत्र यः सन्निपातः सः आतिदेशिकसन्निपातः। तर्हि यदि भवता उच्यते अत्र विघाताभावः अस्ति, सः आतिदेशिकत्वात् आरोपितत्वात् वस्तुतः विघाताभावः नास्ति, अपि तु विघाता एव अस्ति, अतः सन्निपातपरिभाषा प्रवर्तते, तर्हि अतिव्याप्तिपरं भाष्यं सङ्गच्छते। परन्तु यदि तथा उच्यते तर्हि अष्टन्नाम इत्यत्र किमस्ति? अष्टानाम इत्यत्र तर्हि अत्रापि पूर्वत्रा सिद्धमिति शास्त्रेण नलोपस्य असिद्धत्वमिति, नाम नकारः लुप्तेपि नकारः विद्यते एव, अतः अत्रापि यः अष्टान्नामनयोर्मध्ये यः सन्निपातः सः आरोपितः नाम अशास्त्रीयः, अतः अत्रापि तथैव आतिदेशिकसन्निपातविरोधाभावः अस्ति, अतः सः विघाताभावः विघाता एव अस्ति अशास्त्रीयत्वात्, अतः अत्र परिभाषा प्रवर्तते, तेन अष्टानाम् इति न सिद्ध्यति। यदि तत्र उच्यते अत्र आतिदेशिकसन्निपातविघाताभावः अतः परिभाषा न प्रवर्तते तर्हि भाष्यासङ्गत्यापत्तिः एतावता। तत्र सन्निपातपरिभाषादिष्टौ नलोपस्य असिद्धत्वम् इति भवता नैव वक्तुं शक्यम्। अतः यत् भवता नोपधाय नलोपः इति एतद्रूपेण यद् समाधानं दत्तं तन्न साधुः। भवता अष्टानाम् इति साधितं, तत्र यदि हलिविशेषणं न दीयते तर्हि परत्वात् नित्यत्वात् च आदौ आत्मं भवति, तेन नान्तत्वाभावेन षट्संज्ञा अभावात् षट्चतुर्भ्यश्च अनेन शास्त्रेण आमः नुडागमोऽपि न भविष्यति, तर्हि अष्टानामिति इष्टरूपस्य सिद्धिः न भवति इति भवता प्रतिपादितम्। अत्रोच्यते संज्ञापरिभाषाविषये पक्षद्वयं, यथोद्देश्यं संज्ञापरिभाषं कार्यकालं संज्ञापरिभाषम् इति पक्षद्वयमस्ति। तत्र यथोद्देश्यपक्षे यस्मिन् काले अष्टन् आमिति अस्ति तस्मिन् काले अन्तरङ्गत्वात्, नाम अष्टनिति प्रकृतिमात्रसापेक्षत्वेन पूर्वोपस्थितनिमित्तकत्वेन वा अन्तरङ्गत्वात् आदौ षट्संज्ञा भविष्यति, तर्हि आदौ षट्संज्ञा जाता, तदनु अष्टनामित्यवस्थायां परत्वात् नित्यत्वात् च विभक्तौ परतः आत्मं क्रियते, तेन अष्टा आमिति अस्ति, पुनः आत्मं भवति अष्टा आम्, पुनः यथोद्देश्यपक्षे या पूर्वा जाता संज्ञा षट् संज्ञा एकदेशविकृतन्यायेन अत्र किम् आकारान्ते अष्टन् शब्देपि सा संज्ञा सुलभा, अतः तत्रापि षट्त्वव्यवहारः भविष्यत्येव, षट्त्वमादाय अत्रापि नुटः प्राप्तः। एवञ्च तत्र तावत् स्थानीयोद्भावोऽपि योजयति। अत्र शब्दनित्यत्वपक्षे किं भवति? सर्वपदादेशः भवति। यदास्माभिः उच्यते अष्टनः नकारस्य आत्मं भवति तदा शब्द अनित्यत्वम् आगतं, नाम नकारः नष्टः, तत्र आकारः आगतः,
तर्हि किं भवति? शब्दस्य विनाशः भवति, रेखा करणीया, शब्दस्य विनाशः भवति। अतः यतोहि वैयाकरणास्तु शब्दनित्यत्ववादिनः, अतः अस्माभिः शब्दनित्यत्वम् अङ्गीक्रियते। शब्दनित्यत्वपक्षे किं भवति? यस्मिन् पक्षे शब्दः नित्यः तस्मिन् पक्षे समुदायस्य समुदायादेशः भवति। नाम अष्टनिति शब्दस्य स्थाने अष्टा इति शब्दः प्रयोक्तव्यः इति। अतः अष्टन् इति समुदायस्य अष्टा इति समुदायादेशः जाता। अस्मिन् कल्पे किमस्ति? अष्टन् इति स्थाने अस्ति, अष्टा इति आदेशः अस्ति। अतः अनल्विधित्वेन अत्र सन्निपात अनल्विधित्वेन अत्र स्थानिवद्भावः भविष्यति। स्थानिवद्भावेन षट्त्वम् आदाय अत्र नुडागमः सिद्धः। अतः भवता यत् फलं दत्तं हलादौ विभक्तौ इत्यस्य तत् न समीचीनं प्रतिभाति। अतः किमर्थम् अत्र हलिविशेषणम्? तत्र तावत् आदौ यथोद्देशपक्षे षड्संज्ञा कृते यथोद्देश यत् पठनीयमस्ति तत् त्यज्यते, यन्न पठितव्यमस्ति तत् पठति। बहु विविध सम्पन्नायाम्। तर्हि तत्र यथोद्देशपक्षे आदौ आत्वे कृते अष्टा नामित्यत्रापि एकदेशविकृतमनन्यवत् इति न्यायेन अष्टा इत्यत्रापि षट्त्व व्यवहारो भविष्यति। अतः नुड् भवति इति भवता प्रतिपादितं। परन्तु अत्र किमस्ति? अलविधौ उक्तन्यायः अयोगात्, उक्तन्यायस्य अयोगात् नाम अत्र यः षट्चतुर्भ्यश्च इति इत्यनेन नुड्विधिः अस्ति तद् अलविधिः अस्ति। यतोहि अत्र श्रान्ताषडिति शास्त्रमस्ति। नाम शान्तं नान्तञ्च षट्संज्ञा स्यात्। अतः अत्र स्थान्य नाम अल्तोव्याप्यो धर्मः वर्तते शान्तं नान्तमिति नत्वमिति षत्वं नत्वमिति। तद्घटितश्च धर्मः वर्तते शान्तत्वं नान्तत्वमिति। तद्धर्मावच्छिन्नोद्देश्यताकविधिः षट्संज्ञाविधिः। अतः अत्र षट्संज्ञायाः अल्विधित्वेन अल्निमित्तकत्वेन तन्मूलक नाम षट्संज्ञामूलककार्याणामपि नुडादीनामपि नाम अल्विधि भविष्यति। तेन अल्विधित्वात् अनल्विधौ इति निषेधे सति अल्विधौ एकदेशन्यायः न प्रवर्तते इति कृत्वा परिभाषायाः प्रवृत्तिर्नैव भविष्यति। अष्टा इत्यत्र षट्व्यवहारो न भविष्यति। अतः अष्टा तस्मात् परस्मिन् आमः इत्यस्य नुट् नैव भविष्यति षट्संज्ञका भावात्। अतः एकदेशन्यायेन यद् भवता उक्तं तन्न साधुः। दर्शन भवता उक्तं विभक्तौ हलिविशेषणं न दीयते तर्हि किं भवति? विभक्तौ परतः परत्वात् नित्यत्वाच्च आत्वं भवति। तथा न वक्तुं शक्यं। कुतः? यतोहि नित्यापेक्षया अन्तरङ्गस्य बलवत्वम् अस्ति। अतः अन्तरङ्गत्वात् आदौ अष्टनित्यस्य षट्संज्ञा भविष्यति। यतोहि यत्र नान्तत्वेन विभक्तिपरकत्वेन षट्त्व आत्वयोः युगपदप्राप्तिः अस्ति। तर्हि यत्र किं परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषानुसारम् आदौ षट्संज्ञा भविष्यति। षट्संज्ञानिमित्तकत्वेन आमः नुड् भवति, नुडागमः भवति। तदनु आत्वं क्रियते। आत्वे कृते सति अष्टानाम् इति सिद्ध्यति। तर्हि पुनः अस्मिन् सूत्रे हलिविशेषणं किमर्थम्? सूत्रे विभक्तौ इत्यत्र हलिविशेषणं किमर्थं? रायोल् इत्यस्मात् शास्त्रात् अनुवृत्तिद्वारा
लायक न होती कथम तत्र असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषानुसारं तत्र पूर्वोपस्थितिनिमित्तकत्वात् आदौ अन्तरङ्गत्वात् षट्संज्ञा कृते सति पुनः तद्रीत्या एव अष्टानामिति सिद्ध्यति हलिविशेषणं किमर्थमिति प्रश्नः। तर्हि तत्र उच्यते कार्यकालपक्षे तत्र समाधानमस्ति। नाम कार्यकालपक्षे किं भवति, संज्ञासूत्राणां तत्तद्विधिदेशे एकवाक्यता भवति। नाम अत्र श्रान्ताषट् इति शास्त्रेण सह षट्चतुर्भ्यश्च इति शास्त्रस्य एकवाक्यता भविष्यति। तेन शान्तं नान्तञ्च षट्संज्ञकात् परस्य चतुःशब्दाच्च परस्य आमः नुडागमः स्यात् इति तत्र अर्थः भविष्यति। तर्हि अत्र किमस्ति, तत्र इदानीं कार्यकालपक्षे एकवाक्यता कृते सति किं जातम्, इदानीं षट्संज्ञायाः नाम षट्संज्ञायाः निमित्तमस्ति शान्तत्वं नान्तत्वमिति, परन्तु एकवाक्यता कृते सति इदानीं षट्संज्ञायाः अपि निमित्तं किं जातम्, आम् इति जातम् इति कृत्वा यथा अष्टानाविभक्तौ इदं शास्त्रं प्रकृतिप्रत्यय उभयसापेक्षम् अष्टन् एवञ्च विभक्तौ परत उभयसापेक्षं, तथैव श्रान्ताषडिति शास्त्रमपि इदानीं प्रकृतिप्रत्यय उभयसापेक्षत्वेन अत्र तावत् पूर्वोपस्थितिनिमित्तकत्वात् अन्तरङ्गबहिरङ्गभावो न भवति। तेन असिद्धं बहिरङ्गम् इति शास्त्रेण अन्तरङ्गत्वात् आदौ षड् भवति, तदनु असिद्धत्वेन तन्निमित्तं नुड् भवति इति भवता नैव वक्तुं शक्यः। एतावता कारकालपक्षे एव अष्टानामित्यस्य सिद्ध्यर्थं सूत्रेऽस्मिन् हलीति विशेषणम् आवश्यकम्। अत्रैव इदानीं हलिविशेषणं किमर्थम्, किन्तु इदानीं तु अर्थकृत अन्तरङ्गत्वम् आगतं। कथम् अर्थकृतम् अन्तरङ्गत्वम् आगतम्, अर्थकृत अन्तरङ्गत्वपरिभाषायां न स्वीक्रियते। किमुक्तं, कार्यकालपक्षे संज्ञाशास्त्राणां विधिदेशदेशत्वेन तत्र एकवाक्यता भवतु। उभयोः शास्त्रयोः एकवाक्यता बलात् यन्निमित्तं विधे षड्व्यूलुक् इत्यस्य तदेव षट्संज्ञायाः। किन्तु इदानीं विधि निमित्तकत्वेन शास्त्रस्य इदानीम् अर्थनिमित्तकत्वम् अस्ति खलु, अर्थनिमित्तकत्वम् अन्तरङ्गत्वम् आगतम्। इदानीं तद् अर्थके अन्तरङ्गत्वं बहिरङ्गत्वे परिभाषा न प्रवर्तते। यदि कश्चन एवं वदेत् अर्थकृत अन्तरङ्गत्वं गतम्, अतः अत्र एवं वक्तव्यमस्ति इतोपि अग्रे अनेन, अतः अत्र यथोद्देशपक्षमेव ज्ञापनं, कार्यकालपक्षमेव न भवति। कार्यकालपक्षे नास्ति। यथोद्देशपक्षे कथं, यथोद्देशपक्षे तत् यदा तत्र अग्रे आगतं यद् षट्त्वमिति यदस्ति तच्च अल्तो व्याप्यं नास्ति। अतः अत्र सकारान् अतः यथोद्देशपक्षे अल्तविधिः अस्ति, स्थानभावे नागमिष्यति, तदा नागेशेन उच्यते अत्र सकारान्त नान्त संख्यावाचकत्व समानाधिकरणं षट्त्वं धर्मषट्त्वं भविष्यति। तर्हि यथोद्देशपक्षे समानाधिकरणं षट्त्वं न तच्च न अल्पव्याप्तं भविष्यति। अतः स्थानीयभावेन नाम यथोद्देशपक्षे एव तद् उद्देश्यता साक्षात् उद्देश्यतायाः निवेशः अस्ति। साक्षात् उद्देश्यता नास्ति। विधि एव अत्र आगतः। पुनः अष्टन् आविभक्तिसम्पन्नम् अस्मिन् सूत्रे विभक्तिपदं नास्ति तर्हि हल नानुवर्तते। इदं वक्तव्यम् अष्टं विभक्तिं परित्यज्य, तर्हि सूत्रार्थः का भविष्यति। अष्टम शब्दस्य आत्मसा कदा प्रत्यय कर्ता हलादौ प्रत्यय किमपि स्यात्, हलादौ प्रत्यय तर्हि कः दोषः, आदौ प्रत्यय हलादौ प्रत्यय कर्ता भवेत्, का चिन्ता अस्ति। हलादौ प्रत्यय भवेत् तर्हि अष्टमात्रापि दीर्घः स्यात्, हलादि प्रत्ययः अस्ति। अष्टमः का प्रत्ययः अस्ति यत्र जिट् मुट् आगमे कृति गति झट् मुट् अष्टमः दशमः
का प्रत्ययः अस्ति अत्र डट् आदि तदेव उच्यते न इदानीं केवलं संज्ञकम् अद्य उच्चारयामि डिस् प्रत्ययः कश्चन अस्ति मुटागमे कृते सति अष्टमः भवति तर्हि इदं किं जातवान् प्रत्ययः का जातः तर्हि किम् अत्र आगच्छति दीर्घं भवति आत्मं भवति आत्मं भवति आत्मं तर्हि किं रूपं स्यात् अष्टामः अष्टमः न स्यात् अतः विभक्तिग्रहणम् आवश्यकं कुत्र अष्टानाविभक्तिसूत्रे विभक्तिकृते सति विभक्तिकृते सति डट् इति यः प्रत्ययः अस्ति सः विभक्तिसंज्ञकः नास्ति अतः अत्र आत्मं न भवति न भवति निश्चितमस्ति विभक्तिसंज्ञा नास्ति कथं न विभक्तिसंज्ञकः भो तत्र प्राग्दिशो नागच्छति इदं प्राग्दिशो नागच्छति भवता किमुक्तवान् अनेन उक्तमासीत् इदानीं तया किमुक्तमासीत् अष्टन आविभक्तसूत्रे अष्टन आविभक्तो तर्हि अष्टन एकवचनं कथं भो नित्यवचनान् शब्दः अस्ति अष्टन शब्दः नित्यवचनान् आदष्टा संख्या संख्येये इति रीत्या तदा किं भवेत् अष्टना कथम् अष्टभ्यः वक्तव्यमस्ति पाणिनिना अष्टनः आत्मं भवति किम् अष्टानाम् आत्मं भवति विभक्तौ सूत्रं वक्तव्यम् अष्टना विभक्तौ इति कथम् अष्टन इति शब्दः स्वरूपपरकः अष्टं कथं किं न स्वरूपकर्तेन किम् आगच्छति स्वरूपकर्तेन किम् आगच्छति तैः उच्यते चिन्ता नास्ति स्वरूपकर्तेन किम् आगतम् इदानीम् अस्ति न अष्टशब्दः नित्यवचनान्तः तर्हि अष्टना इति पाणिनिना कथम् एकवचनान्तस्य उल्लेखः कृतः कदा अस्ति भवदीयं गमनं अहं गत्वा आगच्छामि तदनन्तरं दक्षिणायनं गमिष्यामि पुनः भविष्यमि अत्र अहं गत्वा आगच्छामि तदनन्तरं गन्तव्यं वदतु तैः स्वरूप अष्टन इत्याकारक आनपूर्वी स च आनपूर्वी एका एकवचनम् आगच्छति आनपूर्वी अष्टन शब्दालुके एकैव अस्ति अर्थः अष्टौ अर्थस्तु शब्दस्तु एकः तादृश स्वरूपमादाय किं वचनम् आगच्छति एकवचनम् आगच्छति इदानीम् अर्थपरत्वं नास्ति शब्दपरत्वमस्ति किं शब्दपरत्वम् अष्टन शब्दस्य रूपाणि कथं भवन्ति तत्र कुत्रापि रूपद्वयं भवति अष्टौ अष्टौ अष्ट अष्ट अष्टाभिः अष्टभिः अष्टभ्य अष्टाभ्य अत्र पुनः श्रावयति चिन्ता न श्रावयति अष्टौ अष्टौ अष्टाभिः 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 लोकोदि न पठिता अस्ति लोकोदि इदम् अस्ति वा न तर्हि श्राव्यते भवान् एव इत्येषां भ्रमः जायते अष्टौ अष्टौ अष्टाभिः अष्टाभ्यः अष्टाभ्यः अष्टानाम् अष्टासु एतद् अपरमपि रूपं भवति किम् अष्ट अष्ट अष्टभिः अष्टभ्यः अष्टभिः भवति आत्मविकल्पेन अष्टभिः अष्टभ्यः अष्टभ्यः अष्टानाम् इदानीम् अष्टभ्यः सर्वे समेषाम् अत्र एत्वं कथं न रामेभ्यः यथा भवति तर्हि अष्टभ्यः अत्र एत्वं कथं न अत्र अदन्तत्वाभावः किमस्ति अत्र तत्र नकारान्तः अस्ति न नकारान्तः अस्ति ओ ब्रह्मा जातः अस्माकमेव ब्रह्मा जातः ओ एवमस्ति नकारान्तः अस्ति सत्यम् अष्टन शब्दः नकारान्तः अतः अदन्तत्वाभावात् नालोपे अदन्तत्वं नास्ति नलोपः नलोपः कथं नलोपः जातः अष्टभ्याम् इत्यत्र अष्टभ्यः इत्यत्र तर्हि असिद्धं भवति नलोपः सूत्रं किमस्ति त्रैपादिकम् एतद्विधायकं सूत्रं सापादिकं तर्हि किं भवति पुरत्रासिद्धमिति ऐक्यदिष्टौ नलोपस्य असिद्धत्वात् एवम् एतत् सर्वं चिन्तनीयं केन सर्वे लकोन्ति पठिता अस्ति न पठिता अस्ति तत् हलन्तपुल्लिन्तकरणं येनेन पठितं प्रथना करणीया आसीत् प्रथना करणीया यदा पठितं तत् करणीयं नास्ति तर्हि किम् अत्र मौनेन भाव्यम् अत्र वचसा भाव्यं वाक्येन भाव्यं किञ्चित् अवश्यमेव वक्तव्यं गुरूणां
स्मरणं भवति इदानीम् इदानीं यत्र यदि कस्मिन् वदति तर्हि वाग्मी भवति यदा आगच्छति कुत्र महाभाष्ये गणे अथर्वशीर्षे आगच्छति न वाग्मी भवति किं किं फलम् आगच्छति सवाग्नि भवति हाँ सर्वमागच्छति तत्त्वस्यामनस्मिन् जगति सवाग्नि भवति हाँ एवम् आगच्छति सर्वं कदापि न पठितमस्ति तदा अत्र यदा वदति गुरूणां सन्निधौ तदा किं भवति वाग्मी भवति